श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतो आनो दिवो बृहतः पर्वदाता सरस्वती जितागन्तुयज्ञम् हवन् देवी जुजुषाणा कृताति शिग्मान्नो वाचमुषति शृणोतु। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। नर्यप्रजां मे गोपाय अमृतत्वाय देवसे जातान्ति निश्यमानाञ्च अमृते सत्ये प्रतिष्ठिताम् अथर्वपितुं मे गोपाय रसमन्नमिहायुषे अरब्धायोषीततनो अविशन्नः पितं कृणो शग्रस्य पशून्मे गोपाय ये च लभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमायुर्पासताम् अहे बुद्धियमन्त्रं मे गोपाय यमृषयस्त्रे विदा विदुः अर्थः सामानि जोगोषि सा हि श्रीरमुता सताम्। शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ताच मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मे अर्चञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामश्च मे दीवादुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शेनञ्च मे सोषा च मे सुजनञ्च मे। ॐ श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। वृषशैलाधिपर एव देवतन्नः वृषभाद्रीश्वर एव देवतन्नः फणिशैलाधिपर एव देवतन्नः भगवान् वेङ्कट एव देवतन्नः श्री श्रीनिवासः परदेवतन्नः श्री श्रीनिवासः परमन्धनन्नः श्री श्रीनिवासः कुलदेवतन्नः श्री श्रीनिवासः परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः गोर्दण्डे द्वीरलक्ष्मीः हृदये सरसजले भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः त्वयितविजयतां सर्वसाम्राज्यलक्ष्मीः।